नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। उत्तरप्रदेश राज्ये अयोध्यायां श्रीरामजन्मभूमिमन्दिरे लब्धस्य वित्तसञ्चयस्य चोरणं कृतमिति व्यवहारे उत्तरप्रदेश रक्षीपुरुषसङ्घेन 8 जनान् विरुध्य व्यवहारं कृतम् अस्ति। सम्भवेऽस्मिन् विशेषण अन्वेषणसङ्घेन समर्पिते प्राथमिकनिर्णयस्य पश्चात्तले एव ईदृश निर्णयः। श्रीरामजन्मभूमि न्यासधारी श्रीकृष्णमोहन महोदयेन कृते व्यवहारे एव निर्णयः प्रारभत। भारतीय न्यायसंहितायाः विविधविभागाः मिलित्वा एव व्यवहारः कुर्वन्ति। राममन्दिरे न्याससङ्घः यः कोऽपि अपराधः न कृतवान् अन्वेषणार्थं रक्षीपुरुषसङ्घैः सह सहकारित्वं करोति इति च प्रस्तौत्। दिल्लीराज्य बस्यान परिवहन मातृकायां केरळराज्ये अपि अत्याधुनिक हाइड्रोजन बस् यानानाम् आगमनं सत्वरकाले एव भविष्यति इति केरळराज्य परिवहनमन्त्री श्री CP जॉन। एतदर्थं KSRTC प्रधान कर्म मेधाविभिः साकं दिल्लीराष्ट्रं सन्दृश्य हाइड्रोजन बस् यानानां प्रवर्तनानि स्वयं निरीक्षते स्म। ग्रीन अधिष्ठित इन्धनानाम् उपभोगस्य प्रोत्साहनं, हाइड्रोजन बस् यानानां सेवनस्य प्रायोगिक साध्यता पठनार्थमेव दिल्लीराज्य सन्दर्शनम्। यात्रामध्ये च देल्ही परिवहनसङ्घाधिकृतैः बस् यानचालकसङ्घैश्च ते भाषणं कृतवन्तश्च। धन्यवादः।